बलिभिः सिंहासने जिनभवन्तिमहं श्रियामि। विश्वादिशो जन्म तो ऑनलाइन देख सकें। प्रथम कलश से अभिषेक करेंगे। ओम ह्रीं श्रीं क्लीं ऐं ऐं हं सं तं तं वं वं मं मं हं हं सं सं तं तं पं पं झं झं झीं झीं क्षीं क्रीं द्रां द्रां ह्रीं ह्रीं द्रवै द्रवै नवोरते भगवते श्रीमते पवित्र जलाभिषेकं करोमि स्वाहा। जलाभिषेकं करोमि स्वाहा। जलाभिषेकं करोमि स्वाहा। तीर्थोत्तम भविनीरे चीरवारद रूपके स्नाप्यामि जलेन स्नाप्यामि स्वाहा। ओम ह्रीं श्रीं भस्मादिवीरान्तं जलेन स्नाप्यामि स्वाहा। ओम ह्रीं श्रीं भस्मादिवीरान्तं जलेन स्नाप्यामि स्वाहा। ओम ह्रीं श्रीं भस्मादिवीरान्तं हमारे मिट जाए कष्ट हमारे, खुल जाए भाग हमारे। श्री जी का अभिषेक करे हम सोते भाप जल ढारा, धुल जाए पाप हमारे, खुल जाए भाग हमारे। जिन्होंने शीश पांडुशिला पर बाबा का शीश पांडुशिला पर अभिषेक शांति धारा करने का परम सौभाग्य प्राप्त किया है, वही क्रम से बाबा का अभिषेक करेंगे और अभिषेक करके अपने अपने पांडुशिला के समीप आ जाएंगे। मस्तिकाभिषेक महा मस्तिकाभिषेक। जय। ॐ ह्रीं श्रीं क्लीं ऐं ह्रं मं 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 बं हं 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 सं सं तं तं पं पं झं झं झीं झीं द्रां द्रां द्रीं द्रीं द्राय द्राय नमो देवी भगवते श्रीमते। ॐ ह्रीं द्रौं पापकण्डे कण्डे जय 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 पचे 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 पचे। ॐ नमो हरं झीं झीं हं यं यं सं छां झीं झीं झौं झं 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 झीं राम ह्रीं ह्रीं रों रं रं रः द्रां द्रीं द्रावे द्रावे नमो देवी भगवती श्रीमते। धैर्ये अस्माकमाच श्रीविद्या सकजीवास्के श्रीकृष्णस्तनवर्तम एवं परम पूजनीय पक्षमणि 15108 सुधा सागर जी महाराज की सह संगे श्रीकृष्णस्तनवर्तम भवतो। श्री श्रीमान डॉक्टर आनंद जी, अमर जी, आलोक जी, आदित्य जी, अनुभव जी, संयम जी, संजीव जी, गोल्डी जी, शिल्पी जी, ईशु जी, महिमा जी, अनिता जी, सोनी जी, समस्त परिवार लखनऊ निवासी ने श्रीमान संजय जी, मोहित जी, शुभम जी, हृदय जी, रेणु जी, शेफाली जी, समस्त पार्टी परिवार बगरू निवासी ने श्रीमान पुष्पेंद्र जी, पुनीत जी, अमित जी, लाभान जी, अयान जी, अक्षांश जी, चित्रा जी, समस्त परिवार आगरा निवास ने श्रीमान मुकेश जी, चेतन जी, मंडलोई, चेतना जी, सुमन जी, मनीषा जी, समस्त परिवार पेटलावा एमपी निवासी है श्रीमान नरेश जी, नितेश जी, समस्त परिवार किशनगढ़ निवासी है श्रीमान प्रकाश जी, गुलाब देवी जी, विनोद जी, बिंदु जी, अपूर्व जी, प्रियांशु जी जैन, शास्त्री नगर जयपुर निवास ने श्रीमान इंद्रजीत जी, मेघावत जी, खांद कॉलोनी बांसवाड़ा निवास ने श्रीमती मुनि देवी जी, प्रेमचंद जी, मानव प्रसाद जी, सुनील कुमार जी, दिनेश कुमार जी, महेंद्र कुमार जी, पंकज जी, एकता, रवि, श्रुति, विभा, यशी, आरना, समस्त बच परिवार रवि के जन्मदिन अवसर पर समस्त बच परिवार सामान्य निवास ने स्वर्गीय श्रीमान श्रीपाल जी कटारिया, श्रीमती विजया देवी जी, अजय जी, माया जी, विजय जी, अनिता जी, संजय जी, मीनाक्षी जी, राज दीदी, पवन सौ सौ विलासता, स्वास्तिका, राहुल देव जी, समस्त कटारिया परिवार जयपुर निवास ने श्रीमान सुशील जी, सुशीला जी जैन, मोदनगर निवास ने श्रीमती मीरा देवी जी, विनीत जी, वैशाली विधि देव पार्टी जयपुर निवास ने श्रीमान सुखपाल श्री दुबी हरि चौहान, श्री जी पीपल दिल्ली निवास ने श्रीमान राकेश, शशि गौरव मणिकाया, शिवानिया, सौरभ, शिवानी, आराम, सीता, रावणाद्या, जैन, नीति, सीधी, चरण, वैशाली नगर जयपुर निवास ने श्रीमान नरेंद्र कुमार, श्रीमती सरोज जी, अक्षय सुचि, सकल पांडे परिवार सामान्य के सुख संबंधी व्यवहार व्यापार वृद्धि हेतु सकल पांडे परिवार श्रीमान कैलाश जी, मानस जी, मीनू जी, रमेश जी, दिशा जी शुभम जी, यश वैभव कुशाग्र विशाल होलिया समस्त परिवार मालवीय जयपुर निवास ने शिवा शांतिलाल जी, अमित जी, सुमित जी जैन से परिवार शालीमार बाग दिल्ली निवास ने श्रीमान उत्तम जी पांडे के स्वास्थ्य लाभार्थम एवं श्रीमान लोकेश जी, निधि जी, तपेश जी, प्रीति जी जैन से परिवार जयपुर निवास ने एक समस्त उपस्थितगण समस्त बोलीकर्ता श्रीरस्तु कांतिरस्तु कल्याणवस्तु स्वाहा। एवं समशांतिकर्ता कार्य सिद्धार्थम सर्वविघ्न श्रीमद्भगवत सर्वज्ञ परमेश्वर परम पवित्र शांतिकर्ता श्री शांति भट्टार पाक पद्मदाना सद्धम श्री बिलादरस्तु सद्धम संशिष्य पशिष्या भगवदंतो ओम विश्वद शिवद्वार्यंतु भगवंत आश्रित श्रीमद अत्यंत उपाधि ज्योतमय प्रभा मणिमणिताय द्वादश गण सहिताय अनंत चतुर्थ सहिताय समश्री ज्ञान लक्ष्मी शोभिताय अष्टादश दोष सहिताय षष्ठत्वागण सहिताय परमेश्वरी पवित्राय समय ज्ञान स्वयं सिद्धाय बुद्धाय परमात्मनि परम सुखाय त्रिलोकमय व्याप्ताय अनंत संसार चक्र परपदनाय अनंत ज्ञान दर्शन सुखात्मदाय त्रिलोक नमस्कार सत्य ज्ञान सत्य भवने बृहत प्रभा मणिमणिताय श्री आनका शास्त्राविका पवन सत्व विनाशनाय धातिकं शराय अजराय अपाय अस्माकं समस्त शांतिकर्ता समस्त उपस्थितगण समस्त बोलिकर्ता व्याधिं मम अवसर में मम सर्वे शांति करो करो मम सर्व तुष्टि करो करो मम सर्व पुष्टि करो करो स्वाहा। मम कामं रतिकामं परिकामं क्रोधं पापमयं च अग्निवायुभयं सर्वशत्रुविघ्नं सर्वोपसर्गं सर्वविघ्नं सर्वराजभयं सचोदुष्मयं सर्व सर्व सिंहादिभयं सघ्रभयं सदोषं मगणानं च सपरमात्रं सर्वातं परघातं च सशूलरोगं कुष्ठरोगं मक्षिरोगं शिरोरोगं जररोगं च सनार्मारी सगजाजमारी सशशिदान वश्वता फुल फलमारी सराष्ट्रमारी सदूर्विता शामिनाग्निमयानि च सर्वे नियम सर्वोनियम सर्वापस्मानि एवस्माकं समशान्तिकर्ता समस्त उपस्थितगण समस्त बोलिकर्ता अशोकमिद दुःखानि अशोकमिद दुःखानि दोष जानकामत दोष मोशी शान से दोष स राजा रत्न करो स विराटनगर के करवत मतदान दोनों संहार रत्न करो सर्वानंदम करो स्वाहा। यस्सुखं त्रिलोकेषु व्याधिवस्तं वारितम् अव्यं क्षेमम् आरोग्यं स्वस्तिरस्तु विनीयते ते शान्तिरस्तु शिवस्तु जयोस्तु नित्यमारोग्यमस्तु एवस्मगणपोदधारं दिशा शिराशपुर शिराज करो दिशाति भगवद्धिनेन्द्र करो दिशाति भगवद्धिनेन्द्र तव विभाति शशाङ्ककान्त मुच्चे स्थितं स्थगित भानुकर प्रतापं मुक्ताफल प्रकर जाल विवृत शोभं प्रख्यापयति जगत परमेश्वर। ॐ अष्टप्रतिहार्य मध्ये छत्रत्रयं स्थापयामि। कलदोतकान्तं उदच शाङ्क शुचि निर्झर वारिधार मुच्चे स्तटं सुरगिरेरिव शात कौम्बं। ॐ अष्टप्रतिहार्य मध्ये दर्शन की बलिहारी है भक्ति भाव से पूजन करते दीपक ज्योति जलाते हैं रोते रोते आते हैं जब हंसते हंसते जाते हैं प्रभु के दर्शन से अब मम स्वरूप का ज्ञान हुआ निदत निकाचित कर्म कटे हैं सम्यक दर्शन प्राप्त हुआ। संगानेर है क्षेत्र अतिशय अतिशयकारी महिमा है ऋषभ देव का अद्भुत वैभव चतुर्थ काल की प्रतिमा है ऋषभ देव का अद्भुत वैभव चतुर्थ काल की प्रतिमा है। ओम मातिशयकारी सांगानेर वाले बाबा के साक्षात चरणारविंद में अनर्घ प्राप्त अर्घम निर्वपामिते।